श्री षष्ठी देवी स्तोत्रम। जिन दंपतियों को संतान प्राप्ति में कठिनाई आ रही है उन्हें षष्ठी देवी का यह स्तोत्र नित्य ही श्रवण करना चाहिए। और हम आपको बता दें कि जो भी महिलाएं गर्भवती हैं उन्हें भी इस स्तोत्र का पाठ नित्य ही श्रवण करना चाहिए, क्योंकि षष्ठी देवी ही गर्भ में पल रहे शिशु की रक्षा करती हैं तथा उसके जन्म के बाद भी वह उसकी रक्षा करती हैं और बालक को लंबी आयु प्रदान करती हैं। षष्ठी देवी ब्रह्मा जी की मानस पुत्री मानी गई हैं, जो हमारे परिवार की भी रक्षा करती हैं, कुल की रक्षा करती हैं। इसके अतिरिक्त सुख सौभाग्य को प्रदान करती हैं, अपार धन प्रदान करती हैं, जीवन को खुशियों से भी भर देती हैं। तो छठ महापर्व के पावन अवसर पर आइए श्रवण करते हैं श्री षष्ठी देवी स्तोत्र। अथ श्री महामंत्रः। ओम ह्रीं षष्ठी देव्यै स्वाहा। श्री षष्ठी देवी स्तोत्रम्। नमो देव्यै महादेव्यै सिद्ध्यै शान्त्यै नमो नमः। स्वभायै देवसेनायै षष्ठी देव्यै नमो नमः। वरदायै पुत्रदायै धनदायै नमो नमः। सुखदायै मोक्षदायै षष्ठी देव्यै नमो नमः। शक्तेः षष्ठांशरूपायै सिद्धायै च नमो नमः। मायायै सिद्धयोगिन्यै षष्ठी देव्यै नमो नमः। पारायै पारदायै च षष्ठी देव्यै नमो नमः। सारायै शारदायै च पारायै सर्वकर्मणां। वालाधिष्ठातृदेव्यै च षष्ठी देव्यै नमो नमः। कल्याणदायै कल्याण्यै फलदाय च कर्मणां। प्रत्यक्षायै च भक्तानां षष्ठी देव्यै नमो नमः। पूज्यायै स्कन्दकान्तायै सर्वेषां सर्वकर्मसु। देवरक्षणकारिण्यै षष्ठी देव्यै नमो नमः। शुद्धसत्त्वस्वरूपायै वन्दितायै नृणां सदा। हिंसाक्रोधैर्वर्जितायै षष्ठी देव्यै नमो नमः। धनं देहि प्रियां देहि पुत्रं देहि सुरेश्वरी। धर्मं देहि यशो देहि षष्ठी देव्यै नमो नमः। भूमिं देहि प्रजां देहि देहि विद्यां सुपूजिते। कल्याणं च जयं देहि षष्ठी देव्यै नमो नमः। इति देवीं च संस्तूय लेभे पुत्रं प्रियव्रतः। यशस्विनं च राजेन्द्रं षष्ठी देवी प्रसादतः। षष्ठी स्तोत्रमिदं ब्रह्मण्यः शृणोति च वत्सरम्। अपुत्रो लभते पुत्रं वरं शुचिर्जीविनं। वर्षमेकं च या भक्त्या संयतेदं शृणोति च। सर्वपापाद्विनिर्मुक्ता महावन्द्या प्रसूयते। वीरपुत्रं च गुणिनं विद्यावन्तं यशस्विनं। शुचिरायुष्मन्तमेव षष्ठी मातृप्रसादतः। काकवन्द्या च या नारी मृतापत्या च या भवेत्। वर्षं सुत्वा लभेत् पुत्रं षष्ठी देवी प्रसादतः। रोगयुक्ते च बाले च पिता माता शृणोति च। मासं च मुच्यते बालः षष्ठी देवी प्रसादतः। नमो देव्यै महादेव्यै सिद्ध्यै शान्त्यै नमो नमः। स्वभायै देवसेनायै षष्ठी देव्यै नमो नमः। वरदायै पुत्रदायै धनदायै नमो नमः।
सुखदायै मोक्षदायै षष्ठीदेव्यै नमो नमः। शक्तेः षष्ठांशरूपायै सिद्धायै च नमो नमः। मायायै सिद्धयोगिन्यै षष्ठीदेव्यै नमो नमः। पारायै पारदायै च षष्ठीदेव्यै नमो नमः। सारायै शारदायै च पारायै सर्वकर्मणां। वालाधिष्ठातृदेव्यै च षष्ठीदेव्यै नमो नमः। कल्याणदायै कल्याण्यै फलदाय च कर्मणां। प्रत्यक्षायै च भक्तानां षष्ठीदेव्यै नमो नमः। पूज्यायै स्कन्दकान्तायै सर्वेषां सर्वकर्मसु देवरक्षणकारिण्यै षष्ठीदेव्यै नमो नमः। शुद्धसत्त्वस्वरूपायै वन्दितायै नृणां सदा हिंसाक्रोधैर्वर्जितायै षष्ठीदेव्यै नमो नमः। धनं देहि प्रियां देहि पुत्रं देहि सुरेश्वरी धर्मं देहि यशो देहि षष्ठीदेव्यै नमो नमः। भूमिं देहि प्रजां देहि देहि विद्यां सुपूजिते कल्याणं च जयं देहि षष्ठीदेव्यै नमो नमः। इति देवीं च संस्तूय लेभे पुत्रं प्रियव्रतः यशस्विनं च राजेन्द्रं षष्ठीदेवी प्रसादतः। षष्ठीस्तोत्रमिदं ब्रह्मण्यः शृणोति च वत्सरम्। अपुत्रो लभते पुत्रं वरं शुचिर्जीविनं। वर्षमेकं च या भक्त्या संयतेदं शृणोति च। सर्वपापाद्विनिर्मुक्ता महावन्द्या प्रसूयते। वीरपुत्रं च गुणिनं विद्यावन्तं यशस्विनं। शुचिरायुष्मन्तमेव षष्ठीमातृप्रसादतः। काकवन्द्या च या नारी मृतापत्या च या भवेत्। वर्षं सुत्वा लभेत् पुत्रं षष्ठीदेवी प्रसादतः। रोगयुक्ते च बाले च पिता माता शृणोति च। मासं च मुच्यते बालः षष्ठीदेवी प्रसादतः। नमो देव्यै महादेव्यै सिद्ध्यै शान्त्यै नमो नमः। स्वभायै देवसेनायै षष्ठीदेव्यै नमो नमः। वरदायै पुत्रदायै धनदायै नमो नमः। सुखदायै मोक्षदायै षष्ठीदेव्यै नमो नमः। शक्तेः षष्ठांशरूपायै सिद्धायै च नमो नमः। मायायै सिद्धयोगिन्यै षष्ठीदेव्यै नमो नमः। पारायै पारदायै च षष्ठीदेव्यै नमो नमः। सारायै शारदायै च पारायै सर्वकर्मणां। वालाधिष्ठातृदेव्यै च षष्ठीदेव्यै नमो नमः। कल्याणदायै कल्याण्यै फलदाय च कर्मणां। प्रत्यक्षायै च भक्तानां षष्ठीदेव्यै नमो नमः। पूज्यायै स्कन्दकान्तायै सर्वेषां सर्वकर्मसु देवरक्षणकारिण्यै षष्ठीदेव्यै नमो नमः। शुद्धसत्त्वस्वरूपायै वन्दितायै नृणां सदा हिंसाक्रोधैर्वर्जितायै षष्ठीदेव्यै नमो नमः। धनं देहि प्रियां देहि पुत्रं देहि सुरेश्वरी धर्मं देहि यशो देहि षष्ठीदेव्यै नमो नमः। भूमिं देहि प्रजां देहि देहि विद्यां सुपूजिते कल्याणं च जयं देहि षष्ठीदेव्यै नमो नमः। इति देवीं च संस्तूय लेभे पुत्रं प्रियव्रतः
यशस्विनं च राजेन्द्रं षष्ठीदेवी प्रसादतः षष्ठीस्तोत्रमिदं ब्रह्मण्यः शृणोति च वत्सरम् अपत्रो लभते पुत्रं वरं शुचिर्जीविनं वर्षमेकं च या भक्त्या संयतेदं शृणोति च सर्वपापाद्विनिर्मुक्ता महावन्द्या प्रसूयते वीरपुत्रं च गुणिनं विद्यावन्तं यशस्विनं शुचिरायुष्मन्तमेव षष्ठीमातृप्रसादतः काकवन्द्या च या नारी मृतापत्या च या भवेत् वर्षं सुत्वा लभेत् पुत्रं षष्ठीदेवी प्रसादतः रोगयुक्ते च बाले च पिता माता शृणोति च मासं च मुच्यते बालः षष्ठीदेवी प्रसादतः नमो देव्यै महादेव्यै सिद्ध्यै शान्त्यै नमो नमः स्वभायै देवसेनायै षष्ठीदेव्यै नमो नमः वरदायै पुत्रदायै धनदायै नमो नमः सुखदायै मोक्षदायै षष्ठीदेव्यै नमो नमः शक्तेः षष्ठांशरूपायै सिद्धायै च नमो नमः मायायै सिद्धयोगिन्यै षष्ठीदेव्यै नमो नमः पारायै पारदायै च षष्ठीदेव्यै नमो नमः सारायै शारदायै च पारायै सर्वकर्मणां वालाधिष्ठातृदेव्यै च षष्ठीदेव्यै नमो नमः कल्याणदायै कल्याण्यै फलदाय च कर्मणां प्रत्यक्षायै च भक्तानां षष्ठीदेव्यै नमो नमः पूज्यायै स्कन्दकान्तायै सर्वेषां सर्वकर्मसु देवरक्षणकारिण्यै षष्ठीदेव्यै नमो नमः शुद्धसत्त्वस्वरूपायै वन्दितायै नृणां सदा हिंसाक्रोधैर्वर्जितायै षष्ठीदेव्यै नमो नमः धनं देहि प्रियां देहि पुत्रं देहि सुरेश्वरी धर्मं देहि यशो देहि षष्ठीदेव्यै नमो नमः भूमिं देहि प्रजां देहि देहि विद्यां सुपूजिते कल्याणं च जयं देहि षष्ठीदेव्यै नमो नमः इति देवीं च संस्तूय लेभे पुत्रं प्रियव्रतः यशस्विनं च राजेन्द्रं षष्ठीदेवी प्रसादतः षष्ठीस्तोत्रमिदं ब्रह्मण्यः शृणोति च वत्सरम् अपत्रो लभते पुत्रं वरं शुचिर्जीविनं वर्षमेकं च या भक्त्या संयतेदं शृणोति च सर्वपापाद्विनिर्मुक्ता महावन्द्या प्रसूयते वीरपुत्रं च गुणिनं विद्यावन्तं यशस्विनं शुचिरायुष्मन्तमेव षष्ठीमातृप्रसादतः काकवन्द्या च या नारी मृतापत्या च या भवेत् वर्षं सुत्वा लभेत् पुत्रं षष्ठीदेवी प्रसादतः रोगयुक्ते च बाले च पिता माता शृणोति च मासं च मुच्यते बालः षष्ठीदेवी प्रसादतः नमो देव्यै महादेव्यै सिद्ध्यै शान्त्यै नमो नमः स्वभायै देवसेनायै षष्ठीदेव्यै नमो नमः वरदायै पुत्रदायै धनदायै नमो नमः सुखदायै मोक्षदायै षष्ठीदेव्यै नमो नमः शक्तेः षष्ठांशरूपायै सिद्धायै च नमो नमः मायायै सिद्धयोगिन्यै
षष्ठीदेव्यै नमो नमः। पारायै पारदायै च षष्ठीदेव्यै नमो नमः। सारायै शारदायै च पारायै सर्वकर्मणां। वालाधिष्ठातृदेव्यै च षष्ठीदेव्यै नमो नमः। कल्याणदायै कल्याण्यै फलदाय च कर्मणां। प्रत्यक्षायै च भक्तानां षष्ठीदेव्यै नमो नमः। पूज्यायै स्कन्दकान्तायै सर्वेषां सर्वकर्मसु। देवरक्षणकारिण्यै षष्ठीदेव्यै नमो नमः। शुद्धसत्त्वस्वरूपायै वन्दितायै नृणां सदा। हिंसाक्रोधैर्वर्जितायै षष्ठीदेव्यै नमो नमः। धनं देहि प्रियां देहि पुत्रं देहि सुरेश्वरी। धर्मं देहि यशो देहि षष्ठीदेव्यै नमो नमः। भूमिं देहि प्रजां देहि देहि विद्यां सुपूजिते। कल्याणं च जयं देहि षष्ठीदेव्यै नमो नमः। इति देवीं च संस्तूय लेभे पुत्रं प्रियव्रतः। यशस्विनं च राजेन्द्रं षष्ठीदेवी प्रसादतः। षष्ठीस्तोत्रमिदं ब्रह्मण्यः शृणोति च वत्सरम्। अपुत्रो लभते पुत्रं वरं शुचिर्जीविनं। वर्षमेकं च या भक्त्या संयतेदं शृणोति च। सर्वपापाद् विनिर्मुक्ता महावन्द्या प्रसूयते। वीरपुत्रं च गुणिनं विद्यावन्तं यशस्विनं। शुचिरायुष्मन्तमेव षष्ठीमातृप्रसादतः। काकवन्द्या च या नारी मृतापत्या च या भवेत्। वर्षं सुत्वा लभेत् पुत्रं षष्ठीदेवी प्रसादतः। रोगयुक्ते च बाले च पिता माता शृणोति च। मासं च मुच्यते बालः षष्ठीदेवी प्रसादतः। नमो देव्यै महादेव्यै सिद्ध्यै शान्त्यै नमो नमः। स्वभायै देवसेनायै षष्ठीदेव्यै नमो नमः। वरदायै पुत्रदायै धनदायै नमो नमः। सुखदायै मोक्षदायै षष्ठीदेव्यै नमो नमः। शक्तेः षष्ठांशरूपायै सिद्धायै च नमो नमः। मायायै सिद्धयोगिन्यै षष्ठीदेव्यै नमो नमः। पारायै पारदायै च षष्ठीदेव्यै नमो नमः। सारायै शारदायै च पारायै सर्वकर्मणां। वालाधिष्ठातृदेव्यै च षष्ठीदेव्यै नमो नमः। कल्याणदायै कल्याण्यै फलदाय च कर्मणां। प्रत्यक्षायै च भक्तानां षष्ठीदेव्यै नमो नमः। पूज्यायै स्कन्दकान्तायै सर्वेषां सर्वकर्मसु। देवरक्षणकारिण्यै षष्ठीदेव्यै नमो नमः। शुद्धसत्त्वस्वरूपायै वन्दितायै नृणां सदा। हिंसाक्रोधैर्वर्जितायै षष्ठीदेव्यै नमो नमः। धनं देहि प्रियां देहि पुत्रं देहि सुरेश्वरी। धर्मं देहि यशो देहि षष्ठीदेव्यै नमो नमः। भूमिं देहि प्रजां देहि देहि विद्यां सुपूजिते। कल्याणं च जयं देहि षष्ठीदेव्यै नमो नमः। इति देवीं च संस्तूय लेभे पुत्रं प्रियव्रतः। यशस्विनं च राजेन्द्रं षष्ठीदेवी प्रसादतः। षष्ठीस्तोत्रमिदं ब्रह्मण्यः
शृणोति च वत्सरम् अपुत्रो लभते पुत्रं वरं शुचिर्जीविनं वर्षमेकं च या भक्त्या संयतेदं शृणोति च सर्वपापाद् विनिर्मुक्ता महावन्द्या प्रसूयते वीरपुत्रं च गुणिनं विद्यावन्तं यशस्विनं शुचिरायुष्मन्तमेव षष्ठीमातृप्रसादतः काकवन्द्या च या नारी मृतापत्या च या भवेत् वर्षं सुत्वा लभेत् पुत्रं षष्ठी देवी प्रसादतः रोगयुक्ते च बाले च पिता माता शृणोति च मासं च मुच्यते बालः षष्ठी देवी प्रसादतः नमो देव्यै महादेव्यै सिद्ध्यै शान्त्यै नमो नमः स्वभायै देवसेनायै षष्ठी देव्यै नमो नमः वरदायै पुत्रदायै धनदायै नमो नमः सुखदायै मोक्षदायै षष्ठी देव्यै नमो नमः शक्तेः षष्ठांशरूपायै सिद्धायै च नमो नमः मायायै सिद्धयोगिन्यै षष्ठी देव्यै नमो नमः पारायै पारदायै च षष्ठी देव्यै नमो नमः सारायै शारदायै च पारायै सर्वकर्मणां वालाधिष्ठातृदेव्यै च षष्ठी देव्यै नमो नमः कल्याणदायै कल्याण्यै फलदाय च कर्मणां प्रत्यक्षायै च भक्तानां षष्ठी देव्यै नमो नमः पूज्यायै स्कन्दकान्तायै सर्वेषां सर्वकर्मसु देवरक्षणकारिण्यै षष्ठी देव्यै नमो नमः शुद्धसत्त्वस्वरूपायै वन्दितायै नृणां सदा हिंसाक्रोधैर्वर्जितायै षष्ठी देव्यै नमो नमः धनं देहि प्रियां देहि पुत्रं देहि सुरेश्वरी धर्मं देहि यशो देहि षष्ठी देव्यै नमो नमः भूमिं देहि प्रजां देहि देहि विद्यां सुपूजिते कल्याणं च जयं देहि षष्ठी देव्यै नमो नमः इति देवीं च संस्तूय लेभे पुत्रं प्रियव्रतः यशस्विनं च राजेन्द्रं षष्ठी देवी प्रसादतः षष्ठी स्तोत्रमिदं ब्रह्मण्यः शृणोति च वत्सरम् अपुत्रो लभते पुत्रं वरं शुचिर्जीविनं वर्षमेकं च या भक्त्या संयतेदं शृणोति च सर्वपापाद् विनिर्मुक्ता महावन्द्या प्रसूयते वीरपुत्रं च गुणिनं विद्यावन्तं यशस्विनं शुचिरायुष्मन्तमेव षष्ठी मातृप्रसादतः काकवन्द्या च या नारी मृतापत्या च या भवेत् वर्षं सुत्वा लभेत् पुत्रं षष्ठी देवी प्रसादतः रोगयुक्ते च बाले च पिता माता शृणोति च मासं च मुच्यते बालः षष्ठी देवी प्रसादतः नमो देव्यै महादेव्यै सिद्ध्यै शान्त्यै नमो नमः स्वभायै देवसेनायै षष्ठी देव्यै नमो नमः वरदायै पुत्रदायै धनदायै नमो नमः सुखदायै मोक्षदायै षष्ठी देव्यै नमो नमः शक्तेः षष्ठांशरूपायै सिद्धायै च नमो नमः मायायै सिद्धयोगिन्यै षष्ठी देव्यै नमो नमः पारायै पारदायै च षष्ठी देव्यै नमो नमः सारायै
शारदायै च पारायै सर्वकर्मणां वालाधिष्ठातृदेव्यै च षष्ठीदेव्यै नमो नमः कल्याणदायै कल्याण्यै फलदाय च कर्मणां प्रत्यक्षायै च भक्तानां षष्ठीदेव्यै नमो नमः पूज्यायै स्कन्दकान्तायै सर्वेषां सर्वकर्मसु देवरक्षणकारिण्यै षष्ठीदेव्यै नमो नमः शुद्धसत्त्वस्वरूपायै वन्दितायै नृणां सदा हिंसाक्रोधैर्वर्जितायै षष्ठीदेव्यै नमो नमः धनं देहि प्रियां देहि पुत्रं देहि सुरेश्वरी धर्मं देहि यशो देहि षष्ठीदेव्यै नमो नमः भूमिं देहि प्रजां देहि देहि विद्यां सुपूजिते कल्याणं च जयं देहि षष्ठीदेव्यै नमो नमः इति देवीं च संस्तूय लेभे पुत्रं प्रियव्रतः यशस्विनं च राजेन्द्रं षष्ठीदेवी प्रसादतः षष्ठीस्तोत्रमिदं ब्रह्मण्यः शृणोति च वत्सरम् अपुत्रो लभते पुत्रं वरं शुचिर्जीविनं वर्षमेकं च या भक्त्या संयतेदं शृणोति च सर्वपापाद्विनिर्मुक्ता महावन्द्या प्रसूयते वीरपुत्रं च गुणिनं विद्यावन्तं यशस्विनं शुचिरायुष्मन्तमेव षष्ठीमातृप्रसादतः काकवन्द्या च या नारी मृतापत्या च या भवेत् वर्षं सुत्वा लभेत् पुत्रं षष्ठीदेवी प्रसादतः रोगयुक्ते च बाले च पिता माता शृणोति च मासं च मुच्यते बालः षष्ठीदेवी प्रसादतः नमो देव्यै महादेव्यै सिद्ध्यै शान्त्यै नमो नमः स्वभायै देवसेनायै षष्ठीदेव्यै नमो नमः वरदायै पुत्रदायै धनदायै नमो नमः सुखदायै मोक्षदायै षष्ठीदेव्यै नमो नमः शक्तेः षष्ठांशरूपायै सिद्धायै च नमो नमः मायायै सिद्धयोगिन्यै षष्ठीदेव्यै नमो नमः पारायै पारदायै च षष्ठीदेव्यै नमो नमः सारायै शारदायै च पारायै सर्वकर्मणां वालाधिष्ठातृदेव्यै च षष्ठीदेव्यै नमो नमः कल्याणदायै कल्याण्यै फलदाय च कर्मणां प्रत्यक्षायै च भक्तानां षष्ठीदेव्यै नमो नमः पूज्यायै स्कन्दकान्तायै सर्वेषां सर्वकर्मसु देवरक्षणकारिण्यै षष्ठीदेव्यै नमो नमः शुद्धसत्त्वस्वरूपायै वन्दितायै नृणां सदा हिंसाक्रोधैर्वर्जितायै षष्ठीदेव्यै नमो नमः धनं देहि प्रियां देहि पुत्रं देहि सुरेश्वरी धर्मं देहि यशो देहि षष्ठीदेव्यै नमो नमः भूमिं देहि प्रजां देहि देहि विद्यां सुपूजिते कल्याणं च जयं देहि षष्ठीदेव्यै नमो नमः इति देवीं च संस्तूय लेभे पुत्रं प्रियव्रतः यशस्विनं च राजेन्द्रं षष्ठीदेवी प्रसादतः षष्ठीस्तोत्रमिदं ब्रह्मण्यः शृणोति च वत्सरम् अपुत्रो लभते पुत्रं वरं शुचिर्जीविनं
वर्षमेकं च या भक्त्या संयतेदं शृणोति च सर्वपापाद्विनिर्मुक्ता महावन्द्या प्रसूयते वीरपुत्रं च गुणिनं विद्यावन्तं यशस्विनं शुचिरायुष्मन्तमेव षष्ठीमातृप्रसादतः काकवन्द्या च या नारी मृतापत्या च या भवेत् वर्षं श्रुत्वा लभेत् पुत्रं षष्ठी देवी प्रसादतः रोगयुक्ते च बाले च पिता माता शृणोति च मासं च मुच्यते बालः षष्ठी देवी प्रसादतः नमो देव्यै महादेव्यै सिद्ध्यै शान्त्यै नमो नमः स्वभायै देवसेनायै षष्ठी देव्यै नमो नमः वरदायै पुत्रदायै धनदायै नमो नमः सुखदायै मोक्षदायै षष्ठी देव्यै नमो नमः शक्तेः षष्ठांशरूपायै सिद्धायै च नमो नमः मायायै सिद्धयोगिन्यै षष्ठी देव्यै नमो नमः पारायै पारदायै च षष्ठी देव्यै नमो नमः सारायै शारदायै च पारायै सर्वकर्मणां वालाधिष्ठातृदेव्यै च षष्ठी देव्यै नमो नमः कल्याणदायै कल्याण्यै फलदाय च कर्मणां प्रत्यक्षायै च भक्तानां षष्ठी देव्यै नमो नमः पूज्यायै स्कन्दकान्तायै सर्वेषां सर्वकर्मसु देवरक्षणकारिण्यै षष्ठी देव्यै नमो नमः शुद्धसत्त्वस्वरूपायै वन्दितायै नृणां सदा हिंसाक्रोधैर्वर्जितायै षष्ठी देव्यै नमो नमः धनं देहि प्रियां देहि पुत्रं देहि सुरेश्वरी धर्मं देहि यशो देहि षष्ठी देव्यै नमो नमः भूमिं देहि प्रजां देहि देहि विद्यां सुपूजिते कल्याणं च जयं देहि षष्ठी देव्यै नमो नमः इति देवीं च संस्तूय लेभे पुत्रं प्रियव्रतः यशस्विनं च राजेन्द्रं षष्ठी देवी प्रसादतः षष्ठी स्तोत्रमिदं ब्रह्मण्यः शृणोति च वत्सरम् अपुत्रो लभते पुत्रं वरं शुचिर्जीविनं वर्षमेकं च या भक्त्या संयतेदं शृणोति च सर्वपापाद्विनिर्मुक्ता महावन्द्या प्रसूयते वीरपुत्रं च गुणिनं विद्यावन्तं यशस्विनं शुचिरायुष्मन्तमेव षष्ठी मातृप्रसादतः काकवन्द्या च या नारी मृतापत्या च या भवेत् वर्षं श्रुत्वा लभेत् पुत्रं षष्ठी देवी प्रसादतः रोगयुक्ते च बाले च पिता माता शृणोति च मासं च मुच्यते बालः षष्ठी देवी प्रसादतः नमो देव्यै महादेव्यै सिद्ध्यै शान्त्यै नमो नमः स्वभायै देवसेनायै षष्ठी देव्यै नमो नमः वरदायै पुत्रदायै धनदायै नमो नमः सुखदायै मोक्षदायै षष्ठी देव्यै नमो नमः शक्तेः षष्ठांशरूपायै सिद्धायै च नमो नमः मायायै सिद्धयोगिन्यै षष्ठी देव्यै नमो नमः पारायै पारदायै च षष्ठी देव्यै नमो नमः सारायै शारदायै च पारायै सर्वकर्मणां वालाधिष्ठातृदेव्यै च
षष्ठीदेव्यै नमो नमः। कल्याणदायै कल्याण्यै फलदाय च कर्मणां प्रत्यक्षायै च भक्तानां षष्ठीदेव्यै नमो नमः। पूज्यायै स्कन्दकान्तायै सर्वेषां सर्वकर्मसु देवरक्षणकारिण्यै षष्ठीदेव्यै नमो नमः। शुद्धसत्त्वस्वरूपायै वन्दितायै नृणां सदा हिंसाक्रोधैर्वर्जितायै षष्ठीदेव्यै नमो नमः। धनं देहि प्रियां देहि पुत्रं देहि सुरेश्वरी धर्मं देहि यशो देहि षष्ठीदेव्यै नमो नमः। भूमिं देहि प्रजां देहि देहि विद्यां सुपूजिते कल्याणं च जयं देहि षष्ठीदेव्यै नमो नमः। इति देवीं च संस्तूय लेभे पुत्रं प्रियव्रतः यशस्विनं च राजेन्द्रं षष्ठीदेवी प्रसादतः। षष्ठीस्तोत्रमिदं ब्रह्मण्यः शृणोति च वत्सरम् अपुत्रो लभते पुत्रं वरं शुचिर्जीविनं वर्षमेकं च या भक्त्या संयतेदं शृणोति च सर्वपापाद्विनिर्मुक्ता महावन्द्या प्रसूयते। वीरपुत्रं च गुणिनं विद्यावन्तं यशस्विनं शुचिरायुष्मन्तमेव षष्ठीमातृप्रसादतः। काकवन्द्या च या नारी मृतापत्या च या भवेत् वर्षं सुत्वा लभेत् पुत्रं षष्ठीदेवी प्रसादतः। रोगयुक्ते च बाले च पिता माता शृणोति च मासं च मुच्यते बालः षष्ठीदेवी प्रसादतः।